दुर्गाष्टकस्तोत्रम् जगन्मात्रे लसत्फललोचनायै समध्यमे आदिशक्ते शिवायै च राजेश्वर्यै सुमङ्गलम् महिषासुरसंहर्ते मायायै माधवानुजे माहेश्वर्यह्युमायै च दुर्गायै ते सुमङ्गलम् सौवर्णाम्बरधारिण्यै ललितायै च शोभने कामेश्वर्यै चण्डिकायै बालायै ते सुमङ्गलम् शाकम्भर्यै कोकवद्यै जयिन्यै विश्वभोगदे सर्वदुःखक्षयङ्कर्यै कालिकायै ते सुमङ्गलम् हिमवन्मेनकापुत्रे तपस्विन्यै शवार्थिनी शङ्करार्धाङ्गवासिन्यै पार्वते ते सुमङ्गलम् वीणापुस्तकधारिण्यै ज्ञानमुद्राङ्कितात्मने मन्दस्मिताय वाण्यै च विधिपत्ने सुमङ्गलम् विष्णुवक्षनिवासिन्यै जगन्मङ्गलकारिणी सदाचारप्रिये तुभ्यं महालक्ष्मी सुमङ्गलम् अर्धन्दुमौळयै शम्भो प्रियायै परदेवते त्रिपुरायै च नन्दिन्यै च भवानी ते सुमङ्गलम् राजेश्वरी च दुर्गा च बालावाणी च कालिका पार्वती च महालक्ष्मी भवानीत्यष्टकं महत्।